श्रीगुरुभ्यो नमः। हरिः ओम्। अथातः स्नेहाध्यायं व्याख्यास्यामः। इति हस्माः भगवानात्रेयः सांख्यैः सङ्ख्यातसङ्ख्येयैः सहासीनं पुनर्वसुं जगद्धितार्थं प्रपच्छ वह्निवेशः स्वसंशयम्। किं योनयः कति स्नेहाः के च स्नेहगुणाः पृथक् कालानुपाते के कस्य कति काश्च विचारणाः कति मात्राः कथं मानाः का च केषूपदिश्यते कश्च केभ्यो हितः स्नेहः प्रकर्षः स्नेहनेचकः स्नेह्याः के न च स्निग्धा स्निग्धातिस्निग्धलक्षणम् किं पानात् प्रथमं पीते जीर्णे किं च हिताहितम् के मृदुक्रूरकोष्ठाः काव्यापदः सिद्धयश्चकाः अच्छे संशोधने चैव स्नेहे का वृत्तिरिष्यते विचारणाः केषु योज्या विधिना केन तत्प्रभो स्नेहस्यामितविज्ञान ज्ञानमिच्छामि वेदितुम् अथ तत्संशयच्छेत्ता प्रत्युवाच पुनर्वसुः स्नेहानां द्विविधा सौम्य योनिः स्थावरजङ्गमा तिलः प्रियालाभिषुकौ विभीतकश्चित्राभयैरण्डमधूकसर्षपाः कुसुम्भबिल्वारुकमूलकातसीनिकोचकाक्षोडकरञ्जशिग्रुकाः स्नेहाशयाः स्थावरसंज्ञितास्तथा स्युर्जङ्गमा मत्स्यमृगाः सपक्षिणः तेषां दधिक्षीरघृतामिषं वसा स्नेहेषु मज्जा च तथोपदिश्यते सर्वेषां तैलजातानां तिलतैलं विशिष्यते बलार्थे स्नेहने चाग्र्यमैरण्डं तु विरेचने कटूष्णं तैलमैरण्डं वातश्लेष्महरं गुरु कषायस्वादुतिक्तैश्च योजितं पित्तहन्त्रपि सर्पिस्तैलं वसा मज्जा सर्वस्नेहोत्तमा मताः येषु चैवोत्तमं सर्पिः संस्कारस्यानुवर्तनात् घृतं पित्तानिलहरं रसशुक्रौजसांहितं निर्वापणं मृदुकरं स्वरवर्णप्रसादनं मारुतघ्नं न च श्लेष्मवर्धनं बलवर्धनं त्वच्यमुष्णं स्थिरकरं तैलं योनिविशोधनं विद्धभग्नाहतभ्रष्टयोनि कर्णशिरोरुचि पौरुषोपचये स्नेहे व्यायामे चेष्यते वसा बलशुक्ररसश्लेष्ममेदो मज्जाविवर्धनः मज्जाविशेषतोऽस्नां च बलकृत्स्नेहनेहितः सर्पिः शरदि पातव्यं वसा मज्जा च माधवे तैलं प्रावृषिनात्युष्णशीते स्नेहं पिबेन्नरः वातपित्ताधिको रात्रा उष्णे चापि पिबेन्नरः श्लेष्माधिको दिवाशीते पिबेच्चामलभास्करे अत्युष्णे वा दिवा पीतो वातपित्ताधिकेन वा मूर्च्छां पिपासामुन्मादं कामलां वा समीरयेत् शीते रात्रौ पिबन् स्नेहं नरः श्लेष्माधिकोऽपि वा आनाहमरुचिं शूलं पाण्डुतां वा समृच्छति जलमुष्णं घृते पेयं यूषस्तैलेऽनुशस्यते वसामज्ञोऽस्तु मण्डः स्यात् सर्वेषूष्णमथाम्बुवा ओदनश्च विलेपी च रसो मांसं पयोदधि यवागुः सूपशाकौ च यूषः काम्बलिकः खडः सक्तवस्तिलपिष्ठं च मद्यं लेहास्तथैव च भक्ष्यमभ्यञ्जनं बस्तिस्तथा चोत्तरबस्तयः गण्डूषः कर्णतैलं च नस्थः कर्णाक्षितर्पणं चतुर्विंशतिरित्येताः स्नेहस्य प्रविचारणाः अच्छपेयस्तु यः स्नेहो न तामाहुर्विचारणां स्नेहस्य सद्भिषग्दृष्टः कल्पः प्राथमकल्पिकः
रसैश्चोपहितस्नेहः समासव्यासयोगिभिः षड्भिस्त्रिषष्ठिधा सङ्ख्यां प्राप्नोत्येकश्च केवलः एवमेताश्चतुष्षष्टिः स्नेहानां प्रविचारणा ओकर्तुव्याधिपुरुषान् प्रयोज्या जानता भवेत् अहोरात्रमः कृत्स्नमर्धाहं च प्रतीक्षते प्रधाना मध्यमा ह्रस्वा स्नेहमात्रा जरां प्रति इति तिस्रः समुद्दिष्टा मात्राः स्नेहस्य मानतः तासां प्रयोगान् वक्ष्यामि पुरुषं प्रति प्रभूतस्नेहनित्याये क्षुत्पिपासासहा नराः पावकश्चोत्तमबलो येषां ये चोत्तमा बले गुल्मिनः सर्पदष्टाश्च विसर्पोपहताश्च ये उन्मत्ताः कृच्छ्रमूत्राश्च गाढवर्चस एव च पिबेयुरुत्तमां मात्रां तस्याः पाने गुणान् शृणु विकाराश्चामयत्येषा शीघ्रं सम्यक् प्रयोजिता दोषानुकर्षिणी मात्रा सर्वमार्गानुसारिणी बल्या पुनर्नवकरी शरीरेन्द्रियचेतसाम् अरुष्कस्फोटपिडका कण्डूपामाभिरर्धिताः कुष्ठिनश्च प्रमीढाश्च वातशोणितिकाश्च ये नातिवह्नाशिनश्चैव मृदुकोष्ठास्तथैव च पिबेयुर्मध्यमां मात्रां मध्यमाश्चापि ये बले मात्रैषा मन्दविभ्रंशा न चातिबलहारिणी सुखेन च स्नेहयति शोधनार्थे च युज्यते ये तु वृद्धाश्च बालाश्च सुकुमाराः सुखोचिताः रिक्तकोष्ठत्वमहितं येषां मन्दाग्नयश्च ये ज्वरातिसारकासाश्च येषां चिरसमुत्थिताः स्नेहमात्रां पिबेयुस्ते ह्रस्वां ये चावराबले परिहारे सुखा चैषा मात्रा स्नेहनबृंहणी वृष्या बल्या निराबाधा चिरं चाप्यनुवर्तते वातपित्तप्रकृतयो वातपित्तविकारिणः चक्षुः कामाः क्षथा क्षीणा वृद्धा बालास्तथा बलाः आयुः प्रकर्षकामाश्च बलवर्णस्वरार्थिनः पुष्टिकामाः प्रजाकामाः सौकुमार्यार्थिनश्च ये दीप्त्योजः स्मृतिमेधाग्निबुद्धीन्द्रियबलार्थिनः पिबेयुः सर्पिरार्ताश्च दाहशस्त्रविषाग्निभिः प्रवृद्धश्लेष्ममेधस्काश्चलस्थूलगलोदराः वातव्याधिभिराविष्टा वातप्रकृतयश्च ये बलं तनुत्वं लघुतां दृढतां स्थिरगात्रतां स्निग्धश्लक्ष्णतनुत्वक्तां ये च काङ्क्षन्ति देहिनः कृमिकोष्ठाः क्रूरकोष्ठास्तथा नाडीभिरर्दिताः पिबेयुः शीतले काले तैलं तैलोचिताश्च ये वातातपसः ये च रूक्षाभाराद्वकर्षिताः संशुष्करेतरुधिरा निष्पीतकफमेधसः अस्थिसन्धिस्सिरास्नायु मर्मकोष्ठमहारुजः बलवान् मारुतो येषां खानि चावृत्य तिष्ठति महश्चाग्निबलं येषां वसासात्म्याश्च ये नराः तेषां स्नेहयिताव्यानां वसापानं विधीयते दीप्ताग्नयः क्लेशसहा घस्मराः स्नेहसेविनः वातार्ताः क्रूरकोष्ठाश्च स्नेह्या मज्जानमाप्नुयुः येभ्यो हितो यो यः स्नेहः सपरिकीर्तितः स्नेहनस्य प्रकर्षो तु सप्तरात्रत्रिरात्रकौ स्वेद्याः शोधयितव्याश्च रूक्षा वातविकारिणः व्यायाममध्यस्त्रीनित्याः स्नेह्याः स्युर्ये च चिन्तकाः संशोधनादृते येषां रूक्षणं सम्प्रवक्ष्यते न तेषां स्नेहनं शस्तमुत्सन्नकफमेधसां
अभिष्यण्णाननगुदा नित्यमन्दाग्नयश्च ये तृष्णामूर्च्छापरीताश्च गर्भिण्यस्तालुशोषिणः अन्नद्विषश्चर्दयन्तो जठरामगरार्दिताः दुर्बलाश्च प्रतान्ताश्च स्नेहग्लानामदातुराः न स्नेह्या वर्तमानेषु ननस्तो कर्मसु स्नेहपानात् प्रजायन्ते तेषां रोगाः सुदारुणाः पुरीशं ग्रथितं रूक्षं वायुरप्रगुणो मृदुः पक्ताखरत्वं रौक्ष्यं च गात्रस्यास्निग्धलक्षणं वातानुलोम्यं दीप्तोऽग्निर्वर्चः स्निग्धमसंहतं मार्दवं स्निग्धता चाङ्गे स्निग्धानामुपजायते पाण्डुता गौरवं जाड्यं पुरीशस्याविपक्वता तन्द्रीररुचिरुत्क्लेशः स्यादतिस्निग्धलक्षणं द्रवोष्णमनभिष्यन्ति भोज्यमन्नं प्रमाणतः नातिस्निग्धमसङ्कीर्णं श्वस्नेहं पातुमिच्छता पिबेत् संशमनं स्नेहमन्नकाले प्रकाङ्क्षिता शुद्ध्यर्थं पुनराहारे नैषे जीर्णे पिबेन्नरः उष्णोदकोपचारी स्यात् ब्रह्मचारी क्षपाशयः शकृन्मूत्रानिलोद्गारानुदीर्णांश्च न धारयेत् व्यायाममुच्छैर्वचनं क्रोधशोकौ हिमातपौ वर्जयेदप्रवातं च सेवेत शयनासनं स्नेहं पीत्वा नरः स्नेहं प्रतिभुञ्जान एव च स्नेहमिथ्योपचाराद्धि जायन्ते दारुणागदाः मृदुकोष्ठस्त्रिरात्रेण स्निह्यत्यच्चोपसेवया स्निह्याति क्रूरकोष्ठस्तु सप्तरात्रेण मानवः गुडमिक्षुरसं मस्तु क्षीरमुल्लोडितं दधि पायसं कृशरां सर्पिः काश्मर्यत्रिफलारसं द्राक्षारसं पीलुरसं जलमुष्णमथापि वा मद्यं वा तरुणं पीत्वा मृदुकोष्ठो विरिच्यते विरेचयन्ति नैतानि क्रूरकोष्ठं कदाचन भवति क्रूरकोष्ठस्य ग्रहण्यत्युल्बणानिला उदीर्णपित्ताल्पकफा ग्रहणी मन्दमारुता मृदुकोष्ठस्य तस्मात् स सुविरेच्यो नरः स्मृतः उदीर्णपित्ता ग्रहणी यस्य चाग्निबलं महत् भस्मी भवति तस्याशु स्नेहः पीतोऽग्नितेजसा स जग्ध्वा स्नेहमात्रां तामोजः प्रक्षारयन् बली स्नेहाग्निरुत्तमां तृष्णां सोपसर्गामुदीरयेत् नालं स्नेहसमुद्धस्य शमायान्नं सुगुर्वपि न चेत् सुशीतं सलिलं नासादयति दह्यते यथैवाशी विषः कक्षमध्यगः स्वविषाग्निना अजीर्णे यदि तु स्नेहे तृष्णा स्याच्छर्दयेद्भिषक् शीतोदकं पुनः पीत्वा भुक्त्वा रूक्षान्नमुल्लिखेत् न सर्पिः केवलं पित्ते पेयं सामे विशेषतः सर्वं ह्यनुरजेद्देहं हत्वा संज्ञां च मारयेत् तन्द्रासोत्क्लेश आनाहो ज्वरः स्तम्भो विसंज्ञता कुष्ठानिकण्डुः पाण्डुत्वं शोफार्शांस्यरुचिस्तृषा जठरं ग्रहणी दोषाः स्थैमित्यं वाक्यनिग्रहः शूलमामप्रदोषाश्च जायन्ते स्नेहविभ्रमात् तत्राप्युल्लेखनं शस्तं स्वेदः कालप्रतीक्षणं प्रतिव्याधिबलं बुद्ध्वा स्रंसनमेव च तक्रारिष्टप्रयोगाश्च रूक्षपानान्नसेवनं मूत्राणां त्रिफलायाश्च स्नेहव्यापत्तिभेषजम् अकाले चाहितश्चैव मात्रया न च योजितः स्नेहो मिथ्योपचाराच्च व्यापद्येतातिसेवितः स्नेहात् प्रस्कन्दनं जन्तुस्त्रिरात्रो परतः पिबेत् स्नेहवद्रवमुष्णं च त्र्यहं भुक्त्वा रसौदनम् एकाहो परतस्तद्वद्भुक्त्वा प्रच्छर्दनं पिबेत् स्यात्वसंशोधनार्थी ये वृत्तिः स्नेहे विरिक्तवत्
स्नेहद्विषः स्नेहनित्या मृदुकोष्ठाश्च ये नराः क्लेशासहा मद्यनित्यास्तेषामिष्ठा विचारणा लावतैत्तिरमायूरहांसवाराः कौक्कुटाः गव्याजौरभ्रमात्स्याश्च रसाः स्युः स्नेहनेहिताः यवकोलकुलत्थाश्च स्नेहाः सगुडशर्कराः दाडिमं दधिसव्योषं रससंयोगसङ्ग्रहः स्नेहयन्ति तिलाः पूर्वं जग्धाः सस्नेहपाणिताः कृशराश्च बहुस्नेहास्तिलकाम्बलिकास्तथा फाणितं शृङ्गवेरं च तैलं च सुरया सह पिबेद्रूक्षोभृतैर्मांसैर्जीर्णेष्णीयाश्च भोजनं तैलं सुराया मण्डेन वसां मज्जानमेव च पिबन् सफाणितं क्षीरं नरः स्निह्याति वातिकः धारोष्णं स्नेहसंयुक्तं पीत्वा सशर्करं पयः नरः स्निह्याति पीत्वा वा सरं दध्नः सफाणितं पाञ्चप्रसृतिकी पेया पायसो माशमिश्रकः क्षीरसिद्धो बहुस्नेहः स्नेहयेदचिरान्नरम् सर्पिस्तैलवसा मज्जा तण्डुलप्रसृतैः कृता पाञ्चप्रसृतिकी पेया पेया स्नेहनमिच्छता शौकरो वा रसस्निग्धः सर्पिर्लवणसंयुतः पीतो द्विर्वासरे यत्नात् स्नेहयेदचिरान्नरम् ग्राम्यानूपौदकं मांसं गुडं दधिपयस्तिलान् कुष्ठी शोथी प्रमेही च स्नेहने न प्रयोजयेत् स्नेहैर्यथार्हं तान् सिद्धैः स्नेहयेदविकारिभिः पिप्पलीभिर्हरितक्या सिद्धैस्त्रिफलयापि वा द्राक्षामलकयूषाभ्यां दध्ना चाम्लेन साधयेत् व्योषगर्भं भिषक् स्नेहं पीत्वा स्निह्यति तं नरः यवकोलकुलत्थानां रसाः क्षारः सुरादधि क्षीरसर्पिश्च तत्सिद्धं स्नेहनीयं घृतोत्तमम् तैलमज्जवसा सर्पिर्बदरत्रिफलारसैः योनिशुक्रप्रदोषेषु साधयित्वा प्रयोजयेत् गृह्णात्यम्बु यथा वस्त्रं प्रस्रवत्यधिकं यथाग्निजीर्यति स्नेहस्तथा स्रवति चाधिकः यथा वाक्लेद्यमृत्पिण्डमासिकं त्वरया जलं स्रवति स्रंसते स्नेहस्तथा त्वरितसेवितः लवणोपहिताः स्नेहाः स्नेहयन्त्यचिरान्नरं तद्ध्यभिष्यन्द्यरूक्षं च सूक्ष्ममुष्णं व्यवायि च स्नेहमग्रे प्रयुञ्जीत ततः स्वेदमनन्तरं स्नेहस्वेदोपपन्नस्य संशोधनमथेतरत् स्नेहाः स्नेहविधिकृत्स्नव्यापत्सिद्धिः स भेषजा यथा प्रश्नं भगवता व्याहृतं चान्द्रभागिना इत्यग्निवेशकृते तन्त्रे चरकप्रतिसंस्कृते श्लोकस्थाने स्नेहाध्यायो नाम 13 अध्यायः।